अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम्। वर्ण्यसमाजातिं सोदाहरणं निरूपयत। वर्ण्यसमा नाम दृष्टान्तधर्मस्य हेतोः पक्षे साधनीयत्वेन आपादनम्। इदञ्च हेतुव्यक्तेः पक्षदृष्टान्त उभयसाधारण्य अभावस्थले सम्भवति। यथा वादी वाक्यं प्रयुङ्क्ते आत्मा द्रव्यं गुणवत्वात् लोष्टवत्। अत्र गुणः दृष्टान्ते रूपादिः पक्षे ज्ञानादिः इति। प्रतिवादी दूषयति आत्मनि लोष्टगतगुणस्य रूपादेः असिद्धत्वात् द्रव्यत्वमिव रूपादिमत्वमपि आत्मनि साधनीयं स्यात् इति। साध्यव्याप्यतावच्छेदकीभूत यद्रूपावच्छिन्नो हेतुः पक्षे वर्तते तद्रूपावच्छिन्न यत्किञ्चिद्व्यक्तिमान् दृष्टान्तो भवितुमर्हति। पक्षगतहेतुव्यक्तिमानेव दृष्टान्तः इति नियमो नास्ति। द्रव्यत्वस्य व्याप्यतावच्छेदकं गुणत्वं तदवच्छिन्नस्य रूपादेः आत्मनि असिद्धत्वेपि गुणत्वावच्छिन्नस्य ज्ञानादेः आत्मनि सिद्धत्वात् आत्मनि रूपादिः न साधनीयः। पूर्वपक्षिणा उक्तदिशा आत्मनि गुणवत्वसाधने सिद्धसाधनम्, रूपवत्वसाधने अशब्दमस्पर्शमरूपमव्ययम् इत्यादिश्रुत्या बाधः। अतः प्रतिवादिनः इदम् उत्तरम् असत्। अवर्ण्यसमाजातिं सोदाहरणं निरूपयत। अवर्ण्यसमा नाम साध्यस्य हेतुत्वेन आपादनम्। यथा वादी वाक्यं प्रयुङ्क्ते आकाशः द्रव्यं गुणवत्वात् लोष्टवत् इति। प्रतिवादी दूषयति लोष्टगतः गुणः रूपादिः पक्षे आकाशे असिद्धः। यथा तेन असिद्धेन गुणेन रूपादिना आकाशे द्रव्यत्वं साध्यते तथा असिद्धेन द्रव्यत्वेन गुणवत्वं साधनीयं स्यात् इति। प्रतिवादिना आकाशः रूपवान् द्रव्यत्वात् इत्यनुमानम् अभिप्रेतं चेत् वायुवादौ व्यभिचारः। साध्याभाववति रूपाभाववति वायौ द्रव्यत्वस्य विद्यमानत्वात् आकाशः गुणवान् द्रव्यत्वात् इत्यनुमानम् अभिप्रेतं चेत् उत्पत्तिकालावच्छिन्नघटादौ व्यभिचारः सिद्धसाधनञ्च। गुणाभाववति उत्पत्तिकालावच्छिन्नघटे द्रव्यत्वस्य विद्यमानत्वात्। अतः प्रतिवादिनः इदम् उत्तरम् असत्। विकल्पसमाजातिं सोदाहरणं निरूपयत। विकल्पसमा नाम हेतुमति धर्मान्तरविकल्पप्रदर्शनपूर्वकं साध्यविकल्प आपादनम्। यथा वादी वाक्यमुक्तवान् मनः सक्रियम् उत्तरदेशसंयोगात् इषुवत् इति। प्रतिवादी आपादयति उत्तरदेशसंयोगी किञ्चिद्वस्तु गुरु यथा इषुः, किञ्चिद्वस्तु लघु यथा वाय्वादी, तथा उत्तरदेशसंयोगी किञ्चिद्वस्तु क्रियावत् यथा इष्वादी, किञ्चिद्वस्तु क्रियाशून्यं मनः भवतु इति। अत्र उत्तरदेशसंयोगित्वं सक्रियत्वव्यभिचारी गुरुत्वव्यभिचारात् इत्यनुमानं पूर्वपक्षिणः अभिप्रेतं तच्च अनुमानं दुष्टं व्यभिचारात्। साध्याभावः सक्रियत्वव्यभिचाराभावः सक्रियत्वाभाववदवृत्तित्वं तद्वति तेजस्त्वे गुरुत्वव्यभिचारः हेतुः वर्तते इति। अतः प्रतिवादिनः इदम् उत्तरम् असत्। साध्यसमाजातिं सोदाहरणं निरूपयत। साध्यसमा नाम दृष्टान्तस्य पक्षसाम्य आपादनम्। यथा वादी वाक्यं प्रयुङ्क्ते वृक्षः सुखदुःख अनुभववान् जीवित्वात् मनुष्यवत् इति। प्रतिवादी आपादयति यथा मनुष्यः तथा वृक्षः इति त्वया यदि उच्यते तदा यथा वृक्षः तथा मनुष्यः इत्यपि आयातं। तथा च वृक्षे इव मनुष्येपि सुखदुःख अनुभवः साधनीयः स्यात् इति। अत्र मनुष्ये सुखाद्यनुभव अनुमानं सिद्धसाधनात् न सम्भवति।
किञ्च सर्वत्र पक्षदृष्टान्तयोः हेतुमत्वेनैव साधर्म्यं विवक्ष्यते न तु सन्दिग्धसाध्यधर्मत्वादिना। अतः प्रतिवादिनः इदम् उत्तरम् असत्। प्राप्तिसमाजातिं सोदाहरणं निरूपयत। प्राप्तिसमा नाम प्राप्त्या दूषकमुत्तरम्। प्राप्तिश्च पक्षे साध्यहेत्वोः सामानाधिकरण्यम्। यथा वादी वाक्यं प्रयुङ्क्ते आत्मा द्रव्यं गुणवत्वात् लोष्टवत् इति। प्रतिवादी दूषयति पक्षे आत्मनि गुणवत्वं द्रव्यत्वरूपसाध्येन समानाधिकरणं सदेव द्रव्यत्वरूपसाध्यस्य साधकं भवेत् न तु लोष्टे द्रव्यत्वसमानाधिकरणं सत् गुणवत्वम् आत्मनि द्रव्यत्वसाधकं भवितुमर्हति। लोष्टादिदृष्टान्तगतस्य गुणस्य रूपादेः पक्षे आत्मनि असिद्धत्वात्। आत्मनि द्रव्यत्वसामानाधिकरण्यञ्च गुणवत्वस्य असिद्धम्। अतः गुणवत्वस्य आत्मनि द्रव्यत्वसाधकत्वं न सम्भवति इति। अत्र पक्षवृत्तिहेतुव्यक्तेः साध्यसमानाधिकरणहेतुव्यक्तेश्च ऐक्यं भवेदिति नियमः पूर्वपक्षिणः अभिप्रेतः। स च नियमः असिद्धः। अपि तु पक्षवृत्तिता अवच्छेदकं साध्यसामानाधिकरण्य अवच्छेदकञ्च रूपं विभिन्नहेतुव्यक्तिनिष्ठमपि एकं भवेत् इत्येव नियमः। तथा च आत्मवृत्तितायाः ज्ञानादिगुणनिष्ठायाः द्रव्यत्वसामानाधिकरण्यस्य रूपादिगुणनिष्ठस्य च एकम् अवच्छेदकं गुणत्वं भवितुमर्हति। तेन अनुगतरूपेण गुणव्यक्तयः द्रव्यत्वं साधयन्ति। तस्मात् प्रतिवादिनः इदम् उत्तरम् असत्। अप्राप्तिसमाजातिं सोदाहरणं प्रतिपादयत। अप्राप्तिसमा अप्राप्त्या दूषकमुत्तरम्। अप्राप्तिश्च पक्षे हेतुसाध्ययोः सामानाधिकरण्याभावः। यथा वादी वाक्यं प्रयुङ्क्ते मनः द्रव्यं संयोगवत्वात् लोष्टवत्। दृष्टान्ते लोष्टे भूमिसंयोगः पक्षे मनसि च इन्द्रियसंयोगः सिद्धः इति। प्रतिवादी दूषयति पक्षे मनसि असिद्धस्य दृष्टान्ते लोष्टे सिद्धस्य भूमिसंयोगस्य पक्षे मनसि साध्यसाधकत्वं यदि स्वीक्रियते तदा हेतोः स्व असामानाधिकरण साध्यसाधकत्व अङ्गीकारात् तेनैव हेतुना सर्वेषां साधनं सम्भवेत्। तथा च स एव हेतुः साध्याभावमपि किमिति न साधयेत् इति। अत्र प्रतिवादिनः अभिप्रेतमनुमानं मनः न द्रव्यं संयोगवत्वात् इति पर्यवस्यति। इदञ्च अनुमानं दुष्टं घटादौ व्यभिचारात्। द्रव्यत्वाभावाभाववति घटे संयोगस्य सत्वात्। विरोधोऽपि अत्र दोषः। तस्मात् प्रतिवादिनः इदम् उत्तरम् असत्। प्रसङ्गसमाजातिं सोदाहरणं निरूपयत। प्रसङ्गसमा नाम साधनविषयकप्रश्नपरम्परा आपादनं। यथा वादी वाक्यं प्रयुङ्क्ते इदम् अरण्यं व्याघ्ररहितं हरिणवत्वात् उद्यानवत् इति। प्रतिवादी आपादयति अरण्यस्य हरिणवत्वे साधनं वक्तव्यं, तत्रापि साधनं प्रदर्शनीयं, तत्र पुनः साधनं प्रदर्शनीयम्, इत्थञ्च अनवस्था इति। अत्र अरण्ये हरिणवत्वं प्रत्यक्षसिद्धम्, अतः न साधनान्तरं वक्तव्यम्, अतः न अनवस्था। तस्मात् प्रतिवादिनः इदम् उत्तरम् असत्। प्रतिदृष्टान्तसमाजातिं सोदाहरणं निरूपयत। प्रतिदृष्टान्तसमा नाम दृष्टान्तान्तरेण तेनैव हेतुना साध्याभाव आपादनं। यथा वादी वाक्यं प्रयुङ्क्ते मनः सक्रियम् उत्तरदेशसंयोगात् इषुवत् इति। प्रतिवादी आपादयति उत्तरदेशसंयोगवत् आकाशं निष्क्रियं निर्णीतमिति। तेन आकाशदृष्टान्तेन तेनैव उत्तरदेशसंयोगेन हेतुना मनसि क्रियाशून्यत्वं सिद्ध्येत्। अत्र मनः निष्क्रियम् उत्तरदेशसंयोगात् आकाशवत्
इति पूर्वपक्ष अनुमानं फलति। तच्च अनुमानं दुष्टं व्यभिचारात्। निष्क्रियत्वाभाववति सक्रिये इषौ उत्तरदेशसंयोगस्य विद्यमानत्वात्। एवं दृष्टान्त असिद्धिरपि दोषः। दृष्टान्तस्य आकाशस्य विभुत्वाद् उत्तरदेश अप्रसिद्धेः। तस्मात् प्रतिवादिनः इदम् उत्तरम् असत्। अनुत्पत्तिसमाजातिं सोदाहरणं निरूपयत। अनुत्पत्तिसमा नाम अनुत्पत्त्या दूषकमुत्तरम्। यथा वादी वाक्यं प्रयुङ्क्ते वायुः द्रव्यं चलनात् जीर्णपर्णवत् इति। प्रतिवादी दूषयति वायौ चलनोत्पत्तेः पूर्वं तत्र चलनरूपहेतोरभावात् तत्र द्रव्यत्वरूपसाध्यं न सिद्ध्यति इति। द्विविधो हेतुः कारको ज्ञापकश्चेति। तत्र कारकस्य अभावे कार्यं नैव भवति। यथा दण्डस्य अभावे घटः नैव जायते। ज्ञापकस्य तु अभावेऽपि ज्ञाप्यं तिष्ठति। यथा ज्ञापकस्य वचनस्य अभावेऽपि भूमौ चिरनिखातः निधिः। चलनवत्वमपि वायौ द्रव्यत्वस्य ज्ञापकहेतुः। अतः चलनविरहदशायामपि तेन ज्ञाप्यं द्रव्यत्वं वायौ भवितुमर्हति। तस्मात् पूर्वपक्षिणा उक्तम् उत्तरम् असत्। संशयसमाजातिं सोदाहरणं प्रतिपादयत। संशयसमा नाम उभयसाधारणधर्मप्रदर्शनपूर्वकं साध्यसंशयस्य उद्भावनम्। वादी वाक्यं प्रयुक्तवान् भूमण्डलं विनाशी सावयवत्वात् घटवत् इति। प्रतिवादी आपादयति भूमण्डले सावयवत्वेन रूपेण विनाशि घटसाधर्म्यं जीव अकर्तृकत्वेन रूपेण अविनाशि गगनसाधर्म्यं च वर्तते। अतः भूमण्डलं विनाशी उत अविनाशी इति। भूमण्डलं विनाशित्वव्याप्य सावयवत्ववत् इति निश्चयो विद्यमानः। भूमण्डलं विनाशी न वा इति संशयं प्रति प्रतिबन्धको भवति। अतः संशयो न जायते। अतः पूर्वपक्षिणा उक्तम् उत्तरम् असत्। प्रकरणसमाजातिं सोदाहरणम् उपवर्णयत। प्रकरणसमा नाम वादिना उक्तहेतोः साध्याभावसाधनाय हेत्वन्तरस्य उद्भावनम्। यथा वादी वाक्यं प्रयुङ्क्ते पार्थिवद्वेणुकं रूपवत् रूपवद्द्रव्य आरम्भकत्वात् तन्तुवत् इति। प्रतिवादी उद्भावयति पार्थिवद्वेणुकं रूपशून्यं स्पर्शाभावात् यथा मनः इति। अत्र वादिना उक्तसाधनस्य रूपवद्द्रव्य आरम्भकत्वस्य रूपवत्वात्मकसाध्यं प्रति व्याप्यत्वात् द्वेणुकात्मकपक्षवृत्तित्वाच्च रूपवत्वसाधकत्वम् अस्ति। प्रतिवादिना उक्तम् अनुमानं तु स्वरूपासिद्धिग्रस्तं भवति। पक्षे पार्थिवद्वेणुके स्पर्शाभावस्य असिद्धत्वात्। अतः पूर्वपक्षिणः इदम् उत्तरम् असत्। अहेतुसमाजातिं सोदाहरणं प्रतिपादयत। अहेतुसमा नाम कालत्रयेऽपि हेतुत्व असम्भवप्रदर्शनेन दूषकमुत्तरम्। यथा वादी वाक्यं प्रयुङ्क्ते गिरिः अग्निमान् धूमात् इति। प्रतिवादी दूषयति धूमः किम् अग्नेः पूर्वकालिकः उत उत्तरकालिकः उत समकालिकः। आद्ये धूमकाले अग्नेरभावात् धूमः अविद्यमानम् अग्निं कथं साधयेत्। द्वितीये अग्नेः धूमात् पूर्वमेव सिद्धत्वात् साधनेन धूमेन किम्। धूमस्य साध्यपूर्वभावित्वविरहात् साधनत्वञ्च कथम्। तृतीये सव्येतरगोविषाणयोरिव एककालीनत्व अविशेषात् अग्निधूमयोः किं साध्यं किं साधनम् इत्यत्र नियामकाभावः इति। अत्र प्रतिवादी त्रिधा धूमस्य अग्निसाधकता प्रतिषेधम् अभिमन्यते। धूमः न अग्निसाधकः अग्निपूर्वकालिकत्वात् अग्नि उत्तरकालिकत्वात् अग्निसमानकालिकत्वात् इति। अत्रापि प्रत्येकहेतोः प्रतिषेधरूपसाध्यात् पूर्वकालिकत्वम् उत्तरकालिकत्वं समानकालिकत्वं वेति विकल्पसम्भवात्
प्रत्येककल्पेऽपि प्रतिवादिना उक्तदोषस्य अनुवर्तनात् धूमस्य अग्निसाधकत्वप्रतिषेधो न सिद्ध्यति। अतः धूमस्य अग्निसाधकत्वं सिद्ध्यति। किञ्च अग्निधूमयोः साध्यसाधनभावः न कार्यकारणभावरूपः अभिप्रेतः, अपि तु ज्ञाप्यज्ञापकभावरूपः। ज्ञाप्यज्ञापकभावश्च समानकालिकयोः विभिन्नकालिकयोश्च सम्भवति। यथा धूमः समानकालिकम् अग्निं ज्ञापयति। महाभारतादिग्रन्थः असमानकालिकान् युधिष्ठिरादीन् ज्ञापयति। अतः साधकत्वप्रतिषेधाय उपन्यस्तम् अनुमानत्रयमपि व्यभिचरितम्। यः यत्समानकालिकः सः तदसाधकः, यः यत्पूर्वकालिकः सः तदसाधकः, यः यदुत्तरकालिकः सः तदसाधकः इति तिस्रः सामान्यमुखीव्याप्तयः पूर्वपक्षिणः अभिप्रेताः, ताः उक्तस्थलेषु व्यभिचरिताः। अतः पूर्वपक्षिणः उत्तरम् असत्। अर्थापत्तिसमाजातिं सोदाहरणं निरूपयत। अर्थापत्तिसमा नाम अर्थापत्याभासेन साध्याभावस्य उद्भावनम्। यथा वादी वाक्यं प्रयुङ्क्ते बीजाङ्कुरादीनि सकर्तृकानि जन्यत्वात् घटवत् इति। प्रतिवादी आपादयति बीजाङ्कुरादीनाम् अकर्तृकत्वं विना पराधीनत्वम् अनुपपन्नम् इति, अन्यथा अनुपपत्या अकर्तृकत्वमेव बीजादीनां सिद्ध्येत् इति। अत्र पराधीनत्वम् अकर्तृकत्वस्य कल्पकम् इति प्रतिवादिनः अभिप्रेतम्। किन्तु पराधीनत्वम् अकर्तृकत्वस्य कल्पकं न भवति। यतोहि तत्कल्पकत्वं नाम तद्व्याप्यत्वम्। अकर्तृकत्वकल्पकत्वञ्च अकर्तृकत्वव्याप्यत्वम्। अकर्तृकत्वाभाववदवृत्तित्वरूपम्। अकर्तृकत्वाभाववति घटे पराधीनत्वं विद्यते। अतः पराधीनत्वम् अकर्तृकत्वकल्पकं न भवति। तस्मात् प्रतिवादिना उक्तः अर्थापत्याभासः असदुत्तरम्। अर्थापत्तिप्रमाणम् येन विना यदनुपपन्नं तेन तत् कल्प्यते। यथा दिवा अभुञ्जानस्य देवदत्तस्य रात्रिभोजनं विना पीनत्वम् अनुपपन्नम्। अतः देवदत्तस्य दिवा अभुञ्जानत्वे सति पीनत्वेन रात्रिभोजनं कल्प्यते। इदं मीमांसकमतम्। अत्र कल्प्यं व्यापकं भवति। यथा रात्रिभोजनं कल्पकं व्याप्यं भवति। यथा दिवा अभुञ्जानत्वे सति पीनत्वम्। यद् अर्थापत्तिप्रमाणम् इत्यङ्गीकृतम् अन्यथा अनुपपत्तिज्ञानं तत् कल्प्यकल्पकयोः व्याप्यव्यापकभाव अवगाहिज्ञानम्। अतः अनुमाने अन्तर्भवति। फलीभूतः कल्प्यस्य व्यापकस्य निश्चयः अनुमितौ अन्तर्भवति। प्रकृते तु प्रतिवादिना उक्तम् अन्यथा अनुपपत्तिज्ञानम् अर्थापत्याभासः बाधितस्य व्याप्यव्यापकभावस्य अवगाहनात् इति। अविशेषसमाजातिं सोदाहरणं निरूपयत। अविशेषसमा नाम केनचिद्रूपेण सर्वेषां दृष्टान्तादविशेष उद्भावनम्। यथा वादी वाक्यं प्रयुङ्क्ते आत्मा अविनाशी उत्पत्तिरहितद्रव्यत्वात् आकाशवत् इति। प्रतिवादी आपादयति अस्तित्वरूपेण आकाशसाधर्म्यं सर्वत्र वर्तते, अतः सर्वम् अविनाशी स्यात् इति। अत्र सर्वम् अविनाशी अस्तित्वात् आकाशवत् इत्यनुमानं प्रतिवादिसम्मतं फलति। तच्च अनुमानं व्यभिचरितम्। अविनाशित्वाभाववति घटादौ अस्तित्वस्य विद्यमानत्वात्। तस्मात् प्रतिवादिनः इदम् उत्तरम् असत्। उपपत्तिसमाजातिं सोदाहरणं निरूपयत। उपपत्तिसमा नाम उभयपक्षसाधारण्येन साधनोपपत्त्या दूषकमुत्तरम्। यथा वादी वाक्यं प्रयुङ्क्ते सुकृताचरणं चिरस्थायिव्यापारवत् विलम्बितफलकत्वात् अनुभववत् इति। प्रतिवादी दूषयति यदि चिरस्थायिव्यापारसाधकं विलम्बितफलकत्वम् उपपद्यते इति सुकृताचरणस्य चिरस्थायिव्यापारवत्वं, तदा
चिरस्थायिव्यापाराभावसाधकं निष्फलत्वमपि उपपद्यते इति चिरस्थायिव्यापाराभावोऽपि सुकृताचरणस्य किं न स्यात् इति। अत्र प्रतिवादिसम्मतम् अनुमानं सुकृताचरणं चिरस्थायिव्यापारशून्यं निष्फलत्वात् इति। तच्च असिद्धिदोषग्रस्तं। पुण्येन पुण्यं लोकं नयति, पापेन पापम् उभाभ्यामेव मनुष्यलोकम् इत्यादि श्रुत्या सुकृताचरणस्य सफलत्वसिद्धेः। अजनितस्मरणस्य संस्कारस्य जनके अनुभवे व्यभिचारदोषश्च। उपलब्धिसमाजातिं सोदाहरणम् उपवर्णयत। उपलब्धिसमानाम वादिना उपदर्शितसाधनाभावेऽपि साध्यस्य उपलब्धिकथनम्। यथा वादी अभिधत्ते शब्दः उत्पत्तिमान् प्रयत्न अनुविधायित्वात् घटवत् इति। प्रतिवादी दूषयति प्रयत्नं विनापि वायुसंयोगवशात् वृक्षशाखाभङ्गेन पटपटेति शब्दस्य जननात् प्रयत्न अनुविधायित्वाभावेऽपि उत्पत्तिः भवति इति। साध्यस्य हेत्वपेक्षया अधिकदेशवृत्तित्वे हेतोः साध्यसाधकत्वं न व्याहन्यते। इत्थञ्च वादिना उक्तहेतोः प्रयत्नाधीनत्वस्य उत्पत्तिमत्वव्याप्यत्वं सम्भवत्येव। अतः प्रतिवादिनः उत्तरम् असत्। अनुपलब्धिसमाजातिं सोदाहरणं निरूपयत। अनुपलब्धिसमानाम अनुपलब्ध्या दूषकमुत्तरम्। वादिना कस्यचित् पदार्थस्य अनुपलब्धिवशात् अस्वीकारे सति अनुपलब्धिवशादेव तत्पदार्थ अनुपलब्धिम् अस्वीकृत्य तत्पदार्थसाधनम् अनुपलब्धिसमा इत्यर्थः। यथा वादी शब्दस्य नित्यत्वम् आवरणवशात् अनुपलब्धिञ्च निराकुर्वन् कथयति शब्दः आवरणशून्यः, सत्यामपि प्रत्यक्षसामग्र्याम् आवरण अनुपलब्धेः, यन्नैवं तन्नैवं यथा जलम् इति। प्रतिवादी दूषयति यदि शब्दस्य आवरण अनुपलब्ध्या हेतुना आवरणाभावः सिद्ध्यति तदा आवरण अनुपलब्धेः अपि अनुपलब्ध्या हेतुना अभावः सिद्ध्येत्। शब्दस्य आवरण अनुपलब्धिः नास्ति अनुपलब्धेः इति प्रयोगः। तथा च शब्दस्य आवरण अनुपलब्ध्यभावसिद्धौ आवरणोपलब्धिः आवरणञ्च सिद्ध्यति इति। प्रतिवादी यदि स्वसम्मतां शब्दस्य आवरण अनुपलब्धिमेव प्रतिषेधति शब्दस्य आवरण अनुपलब्धिः नास्ति अनुपलब्धेः इति, तदा अर्थान्तरेण सह निगृहीतो भवति। यदि शब्दस्य आवरण अनुपलब्धिं न प्रतिषेधति तदा आवरण अनुपलब्ध्या हेतुना शब्दस्य आवरणाभावः सिद्ध्यति इति। तस्मात् प्रतिवादिनः उत्तरम् असत्। नित्यसमाजातिं सोदाहरणं निरूपयत। नित्यसमानाम धर्मस्य नित्यत्व अनित्यत्व विकल्पपूर्वकं धर्मिणः नित्यत्व उद्भावनम्। यथा वादी कथयति स्वर्गः अनित्यः कृतकत्वात् जलबुद्बुदवत् इति। प्रतिवादी दूषयति स्वर्गे विद्यमानः अनित्यरूपः धर्मः नित्यः उत अनित्यः। नित्यश्चेत् धर्मिणं विना धर्मस्य स्थित्यसम्भवात् धर्मिणः स्वर्गस्यापि नित्यत्वमायाति। अनित्यत्वमिति धर्मः स्वर्गगतः अनित्यश्चेत् स्वर्गे अनित्यत्वाभावो अस्ति इति उभयथा स्वर्गस्य नित्यत्वं सिद्ध्यति इति। स्वर्गे विद्यमानम् अनित्यत्वम् अनित्यमेव, तदाश्रयस्य स्वर्गस्य अवस्थानकाले नियमेन तमाश्रित्य अनित्यत्वं तिष्ठति। अतः स्वर्गस्य अनित्यत्वाभावो न भवति इति। तस्मात् प्रतिवादिनः उत्तरम् असत्। अनित्यसमाजातिं सोदाहरणं प्रतिपादयत। अनित्यसमानाम अनित्यदृष्टान्तेन साधर्म्यात् सर्व अनित्यत्व उद्भावनम्। यथा वादी वक्ति अयं देहः अनित्यः कृतकत्वात् घटवत् इति। प्रतिवादी आपादयति प्रमेयत्वेन रूपेण घटसाधर्म्यं सर्वत्र वर्तते, अतः सर्वं घटवत् अनित्यं स्यात् इति।
सर्वम् अनित्यं प्रमेयत्वात् घटवत् इत्यनुमानं प्रतिवादिनः अभिमतं। तच्च अनुमानं व्यभिचरितं। नित्यत्वाभाववति गगनादौ प्रमेयत्वस्य विद्यमानत्वात्। अतः प्रतिवादिनः उत्तरम् असत्। कार्यसमाजातिं सोदाहरणं निरूपयत। कार्यसमा नाम वादिना उक्तहेतोः प्रकृतसाध्यात् अन्यकार्योत्पादकत्वसम्भवाभिधानेन दूषकमुत्तरम्। यथा वादी वाक्यं प्रयुङ्क्ते शब्दः उत्पत्तिमान् प्रयत्न अनुविधायित्वात् घटवत् इति। प्रतिवादी दूषयति प्रयत्न अनुविधायित्वस्य कार्यद्वयं दृश्यते। घटे स्वरूपोत्पत्तिः एवं जले आवरकनिवृत्तिः इति। तथा च शब्दे आवरकनिवृत्तिरूपकार्यान्तरेण प्रयत्नेन अनुविधायित्वरूपहेतोः उपपादनसम्भवात् शब्दस्य उत्पादः न अवश्यं भावि। अतः शब्दस्य नित्यत्वमेव इति। प्रयत्न अनुविधायित्वस्य शब्दे आवरकनिवृत्तिरूपं कार्यं भवितुं नार्हति। शब्द आवरणस्यैव अभावेन तन्निवृत्तेः दुर्घटत्वात्। तस्मात् प्रतिवादिनः उत्तरम् असत्।